इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। वित्तमन्त्री निर्मला सीतारमणः अद्य अस्य वित्तीयवर्षस्य आयव्ययपत्रकं प्रस्तुतवती, यस्मिन् क्षमतानिर्माणे सौविध्येषु च सविशेषं सबलं प्रतिपादितवती। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् एतत् आयव्यय संकल्पपत्रं मेक इन इण्डिया तथा आत्मनिर्भर भारतं चेत्येतयोः पदक्षेपयोः नूतनां गतिं प्रदातुं महत्वाकांक्षी संरचनां प्रस्तौति। औद्योगिकसंघटनैः अस्य आयव्यय संकल्पपत्रस्य स्वागतं विहितं, येन सकलगृह उत्पादनं वर्धिष्यते। अपि च केन्द्रीयमन्त्री एतत् आयव्यय संकल्पपत्रं प्रत्येकं क्षेत्रं, प्रत्येकं वर्गं तथा प्रत्येकं नागरिकं च सशक्तीकर्तुं स्पष्टा योजना इति वर्णितवान्। अथ वार्ताः विस्तरेण। वित्तमन्त्री निर्मला सीतारमणः अद्य लोकसभायाम् अस्य वित्तीयवर्षस्य आयव्ययपत्रकं प्रस्तुतवती। तस्याः एतत् अभिलेखात्मकं नवमम् आयव्ययपत्रकम् अस्ति। वित्तमन्त्री अद्य माघपूर्णिमायाः तथा गुरुरविदासस्य जन्मशताब्द्याः पावनावसरे प्रोक्तवती यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन सदैव परिष्कारार्थं जनहितार्थं च प्राथमिकता प्रदत्ता। अस्मिन् वित्तीय आयव्ययपत्रके आत्मनिर्भर भारतं लक्ष्यीकृत्य लोकनिवेशं सबलं प्रतिपादयन् विनिर्माण परिष्काराणां, राजकोषीय व्यवस्थानां तथा मौद्रिक स्थिरतानां च अनुसरणं विहितवन्तः। एतत् आयव्ययपत्रकं विशेषरूपेण क्षमतानिर्माणेषु परिष्कारेषु च ध्यानं केन्द्रीकरोति। एतत् आयव्ययपत्रकं युवाशक्तिद्वारा सञ्चालितम् इति वित्तमन्त्री उक्तवती। सा अवदत् यत् एतत् आयव्ययपत्रकम् आर्थिक विकासं गतिं प्रदातुं, नागरिकाणां क्षमतानिर्माणस्य आकांक्षां पूरयितुं तथा सबका साथ सबका विकास इति त्रिभिः प्रकल्पैः प्रेरितम् अस्ति, यस्य लक्ष्यं प्रत्येकस्य परिवारस्य, समुदायस्य, क्षेत्रस्य च संसाधनानां, सौविध्यानाम्, अवसराणां प्राप्ति सुनिश्चितं करणीयम् अस्ति। सा अवदत् यत् कृषकाः, अनुसूचितजातयः, अनुसूचितजनजातयः, युवानः, निर्धनाः, महिलाः च विकासस्य लाभाः सम्प्राप्नुयुः। प्रशासनस्य संकल्पः शोषितानां, वञ्चितानां प्रति च ध्यानं प्रदत्तम् अस्ति। वित्तमन्त्रिणा घोषणा कृता अस्ति यत् आगामि पञ्चवर्षेषु भारतं वैश्विक बायोफार्मा निर्माणकेन्द्ररूपेण विकसितुं 10,000 कोटिरूप्यकाणां परिव्ययेन बायोफार्मा शक्ति परियोजना समारप्स्यते। श्रमप्रधान वस्त्रक्षेत्रस्य सुदृढीकरणार्थं वित्तमन्त्री खादी, ग्रामोद्योग, हस्तशिल्पानां प्रोत्साहनाय महात्मा गांधी ग्राम स्वराज उद्यम परियोजनायाः शुभारम्भाय घोषणा विहिता। सा प्रोक्तवती यत् प्रशासनं नगराणां मध्ये विकास संयोजक मार्गरूपेण 7 तीव्रवेग रेलमार्गपथं विकसितं करिष्यति। देशस्य वित्तीयक्षेत्रस्य सुदृढतां प्रकाशयन्ती सा अवदत् यत् प्रशासनेन विकसित भारताय बैंक क्षेत्रे उच्चस्तरीय समितिं निर्मातुं निर्णयं विहितमस्ति, यस्य उद्देश्यं वित्तीय बैंक क्षेत्रस्य व्यापक समीक्षां कृत्वा वित्तीय स्थिरता, समावेशनं तथा उपभोक्ता संरक्षणस्य रक्षणम् अस्ति। कृत्रिम बुद्धिमत्तायाः महत्त्वं वर्णयन्ती वित्तमन्त्री अवदत् यत् प्रौद्योगिक्याः स्वीकरणं कृषकाणां, महिलानां, युवानां तथा दिव्याङ्गजनानां सहैव सर्वेषां जनानां हिताय अस्ति, ये ते नूतनाः अवसराः प्राप्नुयुः। देशे क्रीडाक्षेत्रस्य विकासाय, क्रीडाप्रतिभानां पोषणाय च सा अवदत् यत् प्रशासनम् आगामि दशके क्रीडाक्षेत्रस्य परिवर्तनाय खेलो इंडिया मिशन इत्यस्य शुभारम्भं करिष्यति। प्रशासनं कृषकाणाम् आये वृद्धिं कर्तुं, दिव्याङ्गजनानां कृते मानसिक स्वास्थ्य आघात सम्बन्धी चिकित्सां प्रदातुं, विकासवृत्त्यवसराणां गतिं प्रदातुं, अपि च पूर्वोदय राज्येषु तथा उत्तरपूर्वक्षेत्राणां विकासाय विशेषत्वेन प्रतिबद्धोऽस्ति। सा अरुणाचलप्रदेशे, सिक्किमे, असमे, मणिपुरे, मिजोरमे, त्रिपुरायां च बौद्ध परिपथानां विकासाय एकस्याः योजनायाः समारम्भाय घोषणा कृतवती। सा प्रोक्तवती यत् वित्तीयवर्षे सकलगृह उत्पादस्य 4.3% राजकोषीय अपचितिः भविष्यति इति अनुमानितम्। यद्यपि वर्तमान वित्तीयवर्षे एतत् 4.4% आसीत्। सा अवदत् यत् प्रशासनेन आयकर शुल्क प्रतिवेदनस्य समयसीमा विस्तारिता अस्ति। जनाः जुलाई मासस्य 31 दिनाङ्कपर्यन्तं प्रतिवेदनं दातुं शक्नुवन्ति, तथा व्यावसायिक संस्थाभ्यः, न्यासेभ्यश्च अगस्त मासस्य 31 दिनाङ्कं पर्यन्तं
प्रतिवेदनस्य समयः भविष्यति। वित्तमन्त्री अवदत् यत् 25,200-तमवर्षस्य आयकर अधिनियमः 26,200 वर्षस्य एप्रिल मासस्य प्रथमदिवसात् प्रवर्तयिष्यते। सा एतदपि अवदत् यत् सरलीकृताः आयकरनियमाः तथा प्रपत्राणि शीघ्रमेव अधिसूचितानि भविष्यन्ति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् अस्य वर्षस्य केन्द्रीय आय व्यय पत्रकं मेक इन इंडिया तथा आत्मनिर्भर भारत इति उपक्रमयोः नूतनं प्रगतिं प्रदातुं महत्वाकांक्षी संरचनां प्रस्तौति। एकस्मिन् दृश्यश्रव्य सन्देशमाध्यमेन श्रीमोदी अवदत् यत् अस्य वर्षस्य आयव्यय पत्रकं भारतस्य परिष्काराणां कृते नूतनाम् ऊर्जां तथा गतिं प्रदास्यति। सः अवदत् यत् एतत् अर्थसंकल्पपत्रम् अद्यतनीयाः आकांक्षाः यथार्थतां नयति तथा भारतस्य उज्ज्वल भविष्यस्य आधारं दृढं करोति। प्रधानमन्त्री एतदपि अवोचत् यत् एतत् एकं विशिष्टम् अर्थसंकल्पपत्रमस्ति यत् राजकोषीय अपचितिं न्यूनीकरणे तथा मुद्रास्फीति नियन्त्रणाय केन्द्रितम् अस्ति। बायोफार्मा शक्ति मिशन, सेमीकंडक्टर मिशन 2.0, इलेक्ट्रॉनिक कंपोनेंट मैन्युफैक्चरिंग स्कीम, रेयर अर्थ कॉरिडोर का निर्माण, क्रिटिकल मिनरल्स पर बल, टेक्सटाइल सेक्टर में नई स्कीम, हाईटेक टूल मैन्युफैक्चरिंग को बढ़ावा, चैंपियन एमएसएमईज तैयार करना, ये फ्यूचरिस्टिक है, देश की वर्तमान और भविष्य की आवश्यकताओं का ध्यान रखती है। प्रधानमन्त्री अवदत् यत् अद्यतनीयम् आयव्यय संकल्पपत्रम् ऐतिहासिकम् अस्ति तथा च देशस्य सशक्तानां नारीणां भावनां प्रतिबिम्बयति। सः अवदत् यत् एतद् बहुशः अवसराणां द्वारमस्ति यत् वर्तमानस्य स्वप्नान् साकारयति तथा च भारतस्य उज्ज्वल भविष्यस्य आधारं सुदृढं करोति। श्रीमोदी अस्मिन् विषये सबलं प्रतिपादितवान् यत् एतत् 47,200 वर्षं यावत् भारतं विकसित राष्ट्रं कर्तुं दिशि उच्चतरम् आधारमस्ति। आज भारत जिस रिफॉर्म एक्सप्रेस पर सवार है, इस बजट से उसे नई ऊर्जा, नई गति मिलेगी। जो पाथ ब्रेकिंग रिफॉर्म्स किए गए हैं वो एस्पिरेशन से भरे हुए भारत के साहसिक टैलेंटेड युवाओं को उड़ने के लिए खुला आसमान देते हैं। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् प्रत्येकस्मिन् जनपदे छात्राणां कृते नूतनानां छात्रावासानां निर्माणस्य अभियानं शिक्षाम् अधिकां सुलभां करिष्यति। सः एतदपि अवदत् यत् कृषि, दुग्धोत्पादन, मत्स्यपालन चेत्यादिषु क्षेत्रेषु प्रशासनेन सदैव प्राथमिकता प्रदत्ता। श्रीमोदी अवदत् यत् अस्मिन् आयव्यय पत्रके नारिकेल चन्दन उत्पादने च संलग्नानां कृषकाणां कृते महत्वपूर्णाः उपायाः कृताः सन्ति। सः एतदपि अवदत् यत् आयव्यय पत्रके कृताः प्रावधानाः विभिन्नेषु क्षेत्रेषु नेतॄन् नवप्रवर्तकान् रचनाकाराश्च निर्मास्यन्ति। भारतस्य एसोचैम इति भारतीय वाणिज्य एवं उद्योग मण्डलेन वित्तीय वर्षस्य आयव्यय संकल्पपत्रस्य प्रशंसां कुर्वन् प्रोक्तं यत् एतेन देशस्य सकल गृह उत्पादनं वर्धयितुं साहाय्यं भविष्यति। आकाशवाण्याः वार्ताहरैः सह विशेष संवादे एसोचैम इत्यस्य अध्यक्षः निर्मल के मिण्डा अवदत् यत् आयकर सीमा शुल्क नियमानां सरलीकरणेन व्यापारे सुलभता भविष्यति। सममेव अवदत् यत् एतेन आत्मनिर्भर भारत तथा मेक इन इंडिया इति पदक्षेपानां समर्थनं भविष्यति। मुख्यवार्ताः पुनरेकवारम्। वित्तमन्त्री निर्मला सीतारमणः अद्य अस्य वित्तीयवर्षस्य आयव्यय पत्रकं प्रस्तुतवती, यस्मिन् क्षमता निर्माणे सौविध्येषु च सविशेषं सबलं प्रतिपादितवती। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् एतत् आयव्यय संकल्पपत्रं मेक इन इंडिया तथा आत्मनिर्भर भारतं चेत्येतयोः पदक्षेपयोः नूतनां गतिं प्रदातुं महत्वाकांक्षी संरचनां प्रस्तौति। औद्योगिक संगठनैः अस्य आयव्यय संकल्पपत्रस्य स्वागतं कृतम् इति वार्ताः।